ॐ धर्मस्य हानिमभितः परिदृश्य शीघ्रम् कामारपुष्कर इति प्रथिते समृद्धे ग्रामे सुविप्रसदने ह्यभिजातदेव श्रीरामकृष्ण भगवन् तव सुप्रभातम्। बाल्ये समाध्यनुभवसितपक्षिपङ्क्तिम् सन्दृश्य मेघपटले समवापि येन ईशैक्यवेदनसुखं शिवरात्रिकाले श्रीरामकृष्ण भगवन् तव सुप्रभातम्। नानाविधानैः सनातनधर्ममार्गान् क्रैस्तादिचित्रनियमान् परदेशधर्मान् आस्थाय चैक्यमनयोरनुभूतवांस्त्वं श्रीरामकृष्ण भगवन् तव सुप्रभातम्। हे कालिकापदसरोरुहकृष्णभृङ्गम् मातुः समस्तजगताम् अपि शारदाया ऐक्यं ह्यदर्शितरसा परमं त्वयैव श्रीरामकृष्ण भगवन् तव सुप्रभातम्। राखालतारकहरींश्च नरेन्द्रनाथम् अन्यान् विशुद्धमनसः शशिभूषणादीन् सर्वज्ञ आत्मवयुनं त्वमिहानुशास्ये श्रीरामकृष्ण भगवन् तव सुप्रभातम्।